శ్రీమద్ వాల్మీకి రామాయణం సుందరకాండం సర్గా సర్గాత్రీ దశకం వన్ సలంబ శిఖరే శిఖరేలంబే లంబతో యద ఎదసన్ని సత్వమాస్థాయ మేధావీ హనుమాతజ నిశంకాం మహాసత్వ వివేకపికంజర రమ్యకాననతో యారీం రావణిం శారథాంబుధర ప్రఖ్యై भवनैरुपशोभिताम् सागरोपमनिर्घोषाम् सागरानिलसेविताम् सुपुष्टबलसम्पुष्ठाम् यथैव विटपावतीम् चारुतोरणनिर्यूहम् पाण्डुरद्वारतोरणाम् भुजगाचरिताम् गुप्ताम् शुभाम् भोगवतीमिव ताम् सविद्युद्घनाकीर्णाम् ज्योतिर्घ ज्योतिर्मार्घनिषेविताम् मन्दमारुतसञ्चारम् यथेन्द्रस्यामरावती स्यातकुम्भेन महता प्राकारेणाभिसंवृताम् किङ्किनीजालगोषाभिः पताकाभिरलङ्कृताम् आसाजसहसा हृष्टः प्राकारमभिपेदिवान् विस्मियाविष्टहृदयः पुरीमालोक्य सर्वतः झम्बूनदमयैर्द्वारैः వైఢూర్యకృతై వజ్రస్ఫటికముక్ మణికట్భూషతై తప్తహాటక నిర్యూహై చారు స్ఫాటికాంతరపాసు చారుసంజ్జవేతై శ్రీమద్ శుభై రామాయణం సుందరకాండం దశకం టూ क्रौञ्चबर्हिणसञ्जुष्ठैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् वस्वौकसाराप्रतिमाम् वीक्ष्य नगरीम् ततः खमिवोत्पतितुम् कामम् जहर्षहनुमान्कपिः ताम् समीक्षपुरीम् रम्याम् राक्षसादिपते सुभाम् अनुत्तमाम् वृद्धियुताम् चिन्तयामास वीर्यवान् नेयमन्येन नगरी सख्या दर्शयितुम् बलात् रक्षिता रावणबलैः उद्यथायुधारिभिः कुमुदाङ्गदयोद्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविधयोरपि विविस्वृतस्तनू विवस्वतस्तनूजस्य हरेश्च कुशपर्वनः वृक्षस्य कपिमुख्यस्य मम चैव गतिर्भवेत् समीक्षतु महाबाहोः राघवस्य पराक्रमम् लक्ष्मणश्च च विक्रान्तम् प्रीतिमान कपिः ताम् रत्नवसवनोपेताम् कोष्टागारवतम् सकाम् यन्त्रागारस्थनीम् रुद्धाम् प्रमदामिव भूषिताम् ताम् नष्टतिमिराम् दीप्तैः పాస్వరై మహాగృహై నగరీం రాక్షసేంద్రస్ సదదర్శ మహాకపి అత సార్దూలం ప్రవిశంతం మహాబల నగరీ స్వినూపణ దదర్శ పవనామ శ్రీమద్వాల్మీకిమాయణం సుందరకాండం సర్గత్రి దశకం త్రీ సా తరివరం దృష్ట్వాంకా రావణి स्वयम् एन्वोत्थिथा तत्र विकृता ननदर्शना पुरस्तात्खपिवर्यस्य वायुसूनोरतिष्ठितमुञ्छमाना महानाथम् पवनात्मजम् कस्वम् केन च कार्येण इह प्राप्तो वनालय कथयस्वेहयत्तत्त्वम् यावत्प्राणाधरन्ति ते न सख्यम् खल्वियम् लङ्खा प्रवेष्टुम् वानरत्वया रक्षिता रावणबलैः अभिगुप्ता समन्ततः अतथामब्रवीद्वीरो हनुमानग्रतस्थिताम् कथयिष्यामि ते तत्त्वम् यन्माम् त्वम् परिपृच्छसि का त्वम् पुरद्वारे वतिष्ठसि किमर्थम् चापि माम् रुद्ध्वा निर्भर्चयसिदारुणा हनुमद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनम् क्रुद्ध परुषम् पवनात्मजम् अहम् राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्दश्या रक्षामि नगरीमिमाम् न शक्या मामवज्ञाय प्रवेष्टुम् नगरी त्वया अद्य प्राणैः परित्यक्त स्वप्यसे निहतो मया अहम् हि नगरी लङ्का स्वयम् एव प्लवङ्गम सर्वतः परिरक्षामि ह्येतत्ते कथितम् मया శ్రీమద్ వాల్మీకి రామాయణం సుందరకాండం సర్గా సర్గత్రి దశకం లంకయా వచనం హనుమాన్ హనుమాన్మారుత యత్నవాన్ స హరిశ్రేష్ట స్థిశ శైలయివార సత స్త్రీరు వికృతృష్ట వానరపుంగవ ఆబాషేథ మేధావీ సత్వాన్లవకర్షభ द्रक्ष्यामि नगरीम् लङ्काम् साट्टप्रकारतोरणाम् इत्यत्तमिह सम्प्राप्तः परम् कौतूहलम् हि मे वनान्युपवनानीह लङ्कयाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनम् हि मे तस्य तद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् मामनिर्जिच्छ्य दुर्बुद्धे राक्षसेश्वरपालिताम् न सख्यमद्यथे द्रष्टुम् पुरीयम् वानराधमा ततः स तामुवाच निसाचरीम् दृष्ट्वा पुरीमिमाम् भद्रे पुनर्यास्ये यथागतम् ततः कृत्वा महानादम् सा वै लङ्खाभयावहम् तलेन वानरश्रेष्ठम् ताडयामासवेगिता సార్ధూలంకడితోదసూ మహానాదం వీర్యవాన్ పవనాత్మ తర్తయామాస వామహస్త సోంగులీముష్టినాభిజానైనా హనుమాన్ క్రోధమూర్ఛి శ్రీచేతి మన్యమాన నాతిక్రోధస్వయంకృత శ్రీమద్వాల్మీకిమాయణం సుందరకాండం సర్గాత్రీ दशकम् फैव् सा तु तेन प्रहारेण विह्वलाङ्गी निसाचरी सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञः ताम् दृष्ट्वा विनिपातिताम् कृपाम् चकार तेजस्वी मन्यमानः स्त्रियम् तु ताम् तथो वै भृशसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाच गर्वितम् वाक्यम् हनूमन्तम् प्लवङ्गमम् प्रसीदसु महाबाहो समये सौम्यतिष्ठन्ति सत्त्वमन्तो महाबलाः अहम् तु नगरी लङ्का स्वयम् एव प्लवङ्गम निर्जिताहम् त्वया वीर विक्रमेण महाबलः इदम् तु तथ्यम् शृणु वै ब्रुवन्था मे हरीश्वर स्वयम्भुवा पुरा दत्तम् वरदानम् यथा मम यदा त्वाम् वानरः कश्चित् विक्रमाद्व्यसमानयेत् तथा त्वया हि विघ्नेयम् रक्षसाम् भयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्यतव दर्शनात् स्वयम्भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तम् राज्ञस्तु रावणस्य दुरात्मनः रक्षसाम् चैव सर्वेषाम् विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीम् रावणपालिताम् विदित्स्व सर्वकार्याणि यानि यानीह वाञ्छसी प्रविश्य सपोहताम् हरीश्वर सुभाम् पुरीम् राक्षसमुख्यपालिताम् यदृच्छया त्वम् जनकात्मजां सतीम् विमार्गसर्वत्र गतो यथा सुखम् इत्याशये वाल्मीकिये श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे तृतीयः